नमः नमःकृष्णाय नीलाय शिखिखण्डनिभाय च नमो नीलमधूकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यङ्क्षुधार्ताय नित्यतृप्ताय ते नमः ನಮೋ ಘೋರೌದ್ರಾಯ ಭೇಷಣಾಯ ಕರಾಳಿ ನಮೋ ದೇರ್ಘಾಯ ಶುಷ್ಕ ಕಾಳದಷ್ಟ್ರನಮೋಸ್ತು ತೇ ನಮಸ್ತೆ ಘೋರರೂಪ ದುರೀಕ್ಷ್ಯಾ ನಮಃ ನಮಸ್ತೆಕ್ಷಾ ವಲೀಮುಖನಮೋಸ್ತು ತೇ ಸೂರ್ಯಪುತ್ರನಮಸ್ತೆಸ್ತ ಭಾಸ್ವರೋಭಯದಾ ಅಧೋದೃಷ್ಟೇ ನಮಸ್ತೆಸ್ತು ಸಂವರ್ತಕೋಸ್ತು ತೇ ನಮೋ ಮಂದಗತೆಭ್ಯಂ निष्प्रभाय नमो नमः तपसाज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुः नमस्तेऽस्तु कस्य पात्मजसो नवे तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणात् सिद्धविद्याधरो रगाः त्वयावलोकिताः सौरे दैन्यमासुव्रजन्ति ते यमश्चैव मुनयः सप्ततारकाः राज्यभ्रष्टाः पतन्तीह तव दृष्ट्यावलोकितः त्वयावलोकितास्तेऽपि नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे प्रणत्वाहित्वमर्धितः प्रसादं कुरु मे सौरे प्रणे